अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसा अस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्विष्णुर्वषट्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धुरादिदेवोदिते सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः नगदारी च विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितोरस्को नरो नारायणो हरिः हरो हरप्रिय स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः धर्मेशो धरणीनादो जेयो धर्मभृतांवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्वविस्सर्वं शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्दत्ता जगज्जेता जनातिहा जानकी वल्लभो देवो जयरूपो जयेश्वर क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तदा शेषशायी पन्नगारी वाहनो विष्टरस्रव माधवो मधुरानादो मुकुन्दो मोहनाशन दैत्यारिः पुण्डरीकाक्षो ह्यच्युतो मधुसूदन सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सल नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभु हयग्रीवो जितरिपुरुपेन्द्रो रुक्मिणीपति सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः इति ते कथितान् दिव्यान् नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोरमिततेजसा दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदा राशयः सिद्धिमाप्नुयात्।